अथ श्रीलेखरञ्जनविरचितं सर्वारिष्टनाशक आदित्यकवचम्। ओमस्य श्रीसर्वारिष्टनाशकादित्यकवचस्य ऋषिरनादिरूपः छन्दः नुष्टुप्। देवता श्रीसविता नारायणस्वरूपः। विनियोगः सर्वोपद्रवनिवारणार्थे जपे पाठे च। उदयाचलसमुत्थं सुवर्णाभं दिनेश्वरं। किरणैर्जगदालोक्यं भजे लोकैकदीपनम्। कवचपाठः आदित्यः शिरसि पातु भानुः पातु ललाटकम्। मित्रो दृशौ मे रक्षेत रविर्नासाग्रमेव च। सविता कर्णयो पातु पूषा पातु मुखाम्बुजम्। हिरण्यगर्भो जिह्वा मे वर्चसा वाक्यमावृताम्। अर्ककण्ठं सदा पातु विवस्वान् हृदयस्थलम्। प्रभाकरः करो रक्षेत करुणाभानुरङ्गुलिः। मरीचिर्मं पृष्ठं चतुषारांशुः कटितटम्। भास्करो जनुनि पातु दिवाकरः पदौ सदा। कालघ्नः सर्वतो रक्षेत्तमोघ्नो रात्रिवासरे। उद्यानमार्दी ग्रामे च गृहे युद्धे च रक्षिताम्। आदित्यस्य प्रसादेन ग्रहपीडा प्रणश्यतु। रोगशोकभयारिष्टं दारिद्र्यं च विनश्यतु। यः पठेत् श्रद्धया नित्यं कवचं भास्करार्पितम्। सर्वसिद्धिं लभेदाशु तेजोबलसमन्विता। फलश्रुतिः इदं कवचममलम्। सर्वारिष्टविनाशनम्। पठने धारणे चैव नश्यन्त्युपद्रवाक्षणात्। धनधान्यैषो वृद्धिः आयुकीर्तिः सुखं भवेत्। भक्त्या यः कीर्तयेदेतत् सवितुः कृपया ध्रुवम्। इति श्री सर्वारिष्टनाशकादित्यकवचम्। लेखरञ्जनविरचितं भक्त्या समर्पितम्। पाठकस्य मनोवाञ्छा सविता